तन्नूति ऐन्दशकम् आदौ हैरण्यगर्भी तनुमविकलजीवात्मिकामास्तितस्त्वं जीवत्वं प्राप्य माया गुणगणकचितो वर्तसे विश्वयोगे तद्रोद्वृद्धेन सत्त्वेन तु गुणयुगलं भक्तिभावं गतेन चित्वा सत् त्वं च हित्वा पुरननु पुनरनुपहितो वर्तिता हे त्वमेव सत्त्वोन्मेषात् गदाचित् खलु विषयरसे दोषबोधेऽपि भूमन् भूयोऽप्येषु प्रवृत्ति सतमसि रजसि दुर्निवारा तावद्गुणाश्च कृदितमिह मितस्तानि सर्वाणि रोद्धुं तुर्ये त्वय्येकभक्ति ते शरणमिति भवान् हंसरूपीण्यगादीत् सन्ति श्रेयांसि भूमांसि अपि रुचिविदया कर्मिणां निर्मितानि शूद्रानन्ता शशान्ता बहुविदगतयक् कृष्णदेव्यो भवेयुः त्वं सक्ये ननुमहिततमां श्रेयसां भक्तिमेगां तद् भक्ति आनंद तुल्य कलु विषय जुशाम सम् मदस्केन वास्यात् तुष्ट बुत्ते सुखमे खचरतो बिच्छुताशस्य चाक चाशाह सर्वासि उत्सौकयमयस सलील गुह रहस्य एव दो तो एकमयह सोयम् कल्विन्द्रलोकं कमलजभवनं योगसिद्धिशहृत्याः नाकाङ्क्षि नाकाङ्क्षति एतदास्तां स्वयमनुपतिते मोक्षसौख्ये अपि अनीह त्वद्भक्तो बाध्यमानोऽपि च विषयरसैर् इन्द्रिया शान्तिहेतोर्भक् तेवा क्रम्या माने भुनारापी कलोस कलोताई दुर्बलाई नापी जहिया हैं सप्ताचिर दीपितारचिर दाखती किलायता प्रपंचम तद्ब ति योगे तदैव प्रदद प्रदहति दुरितं दुर्मदस्तेन्द्रियानां चिद्दात्रीभावमुच्चैर्वपुषि च पुलकम् अशपाष्पं हित्वा चित् शुद्धि शुद्धियेत्कथं वा किमबहु तपसा विद्यया वीतभक्तेः त्वद्गातास्मादसिद्धाञ्जनसततमरीमृञ्जमानोऽयमात्मा चक्षुर्भक्तत्वसूक्ष्मं भजति न तु तदाभि अस्तया तर्कगोट्याम् ज्ञानं ते शीलयेयं समतनुसुखभत्तासनो नासिघाक्र न्यस्ताक्षपूरगात्यै जितपवनपतश्चित्तपद्मं त्ववाञ्छम् ऊर्ध्वाग्रं भावयित्वा रवितुषिकिनः संविचिन्त्योपरिष्टाद् तत्स्रस्तं भावये त्वां सलजजलधर स श्यामलं कोमलाङ्गम् आनीलश्लक्ष्णकेशं ज्वलितमकरसत् कुण्डलं मन्दहासी अन्धार्द्रं कौस्तुभश्रीपरिगदवनमालोर्हाराभिरामं श्रीवत्साङ्गं सुबाहुं मृतुलसदुधरं काञ्चनचायचेलं चारुस्निग्धोर्मम्बोर्हलितपदं भावयेहं भवन्तं सर्वाङ्गेष्वङ्गरङ्गकुतुकमतिमुहोर् ता रयन्नष चित्तं तत्रापि एकत्र युञ्जे वदनसरसिजे सुन्दरे मन्दहासे तत्रालीनं तु चेत् परमसुखचिदद्वैतरूपे विदन्वन् अन्यन्नो चिन्तयेयं मुहुर्ति भवेयम् इत्थं दुध्यानयोगे सति पुनरणिमादि अष्टसंसिद्धयस्ताः दूरश्रुद्ध्यादयोऽपि हि अहमहमिकया सम्पते युर्मुरारे त्वत्सम्भालम्बावकम् अखिलमिदं नाद्रिये कामयेऽहं त्वामे आनन्दपूर्णं पवनपुरपते पाहि मां सर्वतापा श्री हरे नमः